हरिः ओम् तत्सत्। श्रीगुरुभ्यो नमः। हरिः ओम्। अथ गरुडकवचम्। अस्य श्री गरुडकवच स्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्ठुप् छन्दः श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिवदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः
नाभिं पातु महातेजा कटिं मे पातु वायुनः ऊरो मे पातु उरगिरिकुल्फौ विष्णुरतः सदा पादौ मे तक्षकसिद्धः पातु पादाङ्गुलिंस्तथा रोमकूपानि मे वीरो त्वच्चं पातु भयापः इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे श्रीगरुडकवचं सम्पूर्णम्। हरिः ओम् तत्सत्।